संसदः उभयोः सदनयोः राष्ट्रपतेः अभिभाषणम् आश्रित्य धन्यवादप्रस्तावविषये चर्चा अद्य। प्रधानमन्त्री धन्यवादप्रस्तावे चर्चाक्रमे प्रत्युत्तरिष्यति। भाजपादलेन स्वीय लोकसभा सांसदेभ्यः सदने एव स्थातुं निर्देशः ख्यापितः। झारखण्डराज्ये चम्पै सोरेन इत्यस्य प्रशासनस्य शक्तिपरीक्षणमद्य। सदने विश्वासमतं प्राप्तुं प्रयतेत असौ। पूर्वमुख्यमन्त्री हेमंत सोरेन इत्यसौ अपि अत्र भागं गृह्णीयात्। उत्तराखण्ड विधानसभायाः विशेषसत्रम् अद्य प्रभृति। राज्ये समाननागरिकसंहितायै कार्यान्वयनस्य सज्जताः। इतः पूर्वं मन्त्रिमण्डलसभायां समाननागरिकसंहितायाः प्रारूपस्य अनुमोदनम् अभवत्। उच्चतमन्यायालयः अद्य ज्ञानवापी प्रकरणे वादश्रवणं करिष्यति। परिसरे प्राप्तस्य शिवलिङ्गस्य प्राचीनत्वं ज्ञातुं वैज्ञानिकसर्वेक्षणस्य आग्रहम् आलक्ष्य हिन्दूपक्षस्य याचिकायां न्यायालयः वादश्रवणं करिष्यति। उत्तरभारते बहुत्र वृष्टिः हिमपातः च। एताभ्यां शैत्यं तत्र तत्र वृद्धिं गतम्। शिमलानगर्यां हिमपातः। जम्मूकश्मीरस्य गुल्मर्ग पुञ्च स्थलयोः अपि प्रबलः हिमपातः। विशाखापत्तनम इत्यत्र भारते इंग्लैंड दलयोः मध्ये क्रिकेट क्रीडायाः द्वितीय निकषस्पर्धा रोमाञ्चपूर्णस्तरे। इंग्लैंड दलेन एकक्रीडकहानिपुरस्सरं 67 धावनाङ्काः अर्जिताः। भारतं नवक्रीडकान् बहिष्कर्तुम् अद्य प्रयतेत। अभिवादये, अहमस्मि नीतेश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ वार्ताः विस्तृतीकृताः। गुवाहाटीनगर्याः खानापारा क्षेत्रस्य पशुचिकित्सामहाविद्यालयस्य क्रीडाङ्गणे समागतेन जनसमूहेन ह्यः प्रधानमन्त्रिणः नरेन्द्रमोदिनः भव्यं स्वागतं कृतम्। द्विदिनात्मके असमप्रवासकाले प्रधानमन्त्री राज्यस्य विकासाय 11,000,000,000 उपायनपरां घोषणां समेत्य विविधपरियोजनानाम् उद्घाटनं शिलान्यासम् अपि कृतवान्। सः तत्र अवदत् यत् विगत 10 वर्षेषु वर्तमानप्रशासनेन असमसहितस्य सम्पूर्णस्य एव पूर्वोत्तरभारतस्य समुचितविकासः कृतः। प्रधानमन्त्रिणा समुद्घुष्टानां परियोजनानां मध्ये कामाख्यामन्दिरं प्रति आगम्यमानेभ्यः श्रद्धालुभ्यः नाम तदीयसुविधायै मातृका कामाख्या दिव्या परियोजना इत्येतस्याः अपि शिलान्यासः तत्र अन्तर्भूतः। अत्र तीर्थयात्रिकाणां कृते विश्वस्तरीयाः सुविधाः प्रदास्यन्ते। प्रधानमन्त्रिणा उक्तं यत् भाजपा प्रशासनं सम्मिल्य विकासे रिक्तविषये च यथाशक्तिं कार्यं करोति। एतदतिरिक्तं प्रधानमन्त्रिणा पादकन्दुकक्रीडायाः विश्वस्तरीयस्य क्रीडाङ्गणस्य विकासाय करीमनगरे च चिकित्सामहाविद्यालयस्य संस्थापनाय आधारशिला उपन्यस्ता। अपरत्र 34 कोटिरूप्यकतः अधिकराशेः व्ययेन अनेन मार्गोन्नयनपरियोजनानाम् आधारशिलापि प्रधानमन्त्रिणा उपन्यस्ता। गोपीनाथ विमानस्थानक सम्बद्धानां मार्गाणामपि आधारशिलास्थापनम् अत्र अन्तर्भूतम्। एतदतिरिच्य 1000 किलोमीटर मितानां 43 मार्गाणाम् अथ 38 सेतूनां समुन्नयनकार्यम् इह सम्मिलितमस्ति। 2014 तक यहाँ सिर्फ 10,000 किलोमीटर नेशनल हाईवे हुआ करते थे। पिछले 10 वर्षों में ही हमने 6,000 किलोमीटर के नए नेशनल हाईवे बनाए हैं। आज 2 और नई सड़क परियोजनाओं का उद्घाटन हुआ है। इससे अब ईटानगर तक कनेक्टिविटी और बेहतर होगी। आप सभी लोगों की मुश्किलें और कम होगी। साथियों, आज पूरा देश कह रहा है
कि मोदी की गारंटी यानी गारंटी पूरा होने की गारंटी है। उच्चतमन्यायालयः अद्य ज्ञानवापी प्रकरणे वादश्रवणं करिष्यति। परिसरे प्राप्तस्य शिवलिङ्गस्य प्राचीनत्वं ज्ञातुं वैज्ञानिकसर्वेक्षणस्य आग्रहम् आलक्ष्य हिन्दुपक्षस्य याचिकायां न्यायालयः वादश्रवणं करिष्यति। एतदतिरिक्तं न्यायालयः हिन्दुपक्षस्य तम् आग्रहं श्रोष्यति यस्मिन् हिन्दुपक्षेण परिसरस्य सर्वाणि 10 गर्भगृहाणि उद्घाट्य तत्र सर्वेक्षणस्य आग्रहः कृतः आसीत्। अस्य प्रकरणस्य निर्वाह्यताविषये मुस्लिमपक्षस्य याचिकायां न्यायालयः वादश्रवणं करिष्यति। मुस्लिमपक्षस्य कथनमस्ति यत् अन्तः परिसरे शृङ्गारगौरीदेव्याः पूजायाः अधिकारग्रहपरा याचिका नास्ति वादश्रवणयोग्या। झारखण्ड विधानसभायाम् अद्यारभ्य द्विदिवसीयं विशेषसत्रम् आकारितम्। अत्र हि चम्पै सोरेन् इत्यस्य प्रशासनस्य शक्तिपरीक्षणं भविष्यति। राज्यपालः CP राधाकृष्णन् इत्यसौ नूतनप्रशासनाय बहुमतं सिद्धयितुं 10 दिवसानां समयं दत्तवान्। विधानसभायां दलस्थित्यनुसारं सम्प्रति झारखण्ड मुक्तिमोर्चा दलस्य नेतृत्वस्य विपक्षसंयुतेः हानेः सम्भावना नास्ति। एतस्मिन् समये सर्वाणि दलानि उत्तमसज्जतया विधानसभासत्रम् आगन्तुं विमर्शं कुर्वन्ति। न्यायालयेन पूर्वमुख्यमन्त्रिणे हेमन्त सोरेन् इत्यस्मै अपि विधानसभायां तलपरीक्षायाम् उपस्थितः भवितुम् अनुमतिः दत्ता। इदानीं हैदराबादतः JMM दलस्य कांग्रेस दलस्य च विधायकाः रांचीनगरात् प्रत्यागताः सन्ति। भाजपा इत्येतत् दलम् आगामि लोकसभा निर्वाचनमालक्ष्य राष्ट्रव्यापी ग्रामं प्रति चलत इत्येतद् अभियानं चालयति। अभियानमेतत् 11 फरवरी मासस्य 11 दिनाङ्कं यावत् प्रचलेत्। एतस्मिन् काले 7 लक्षाधिकेषु ग्रामेषु नगरेषु किंवा तत्रत्येषु सर्वमतदानोपकेन्द्रेषु दलीयाः कार्यकर्तारः उपस्थिताः स्युः। एतस्मिन् अभियाने दलनेतारः मोदीप्रशासनस्य उपलब्धिः योजनाः च जनान् प्रति प्रसारयेयुः। एतस्मिन् प्रायः 30 लक्षाधिकाः श्रमिकाः अपि भागं गृह्णीयुः। एतस्य अभियानस्य उद्देश्यं मोदीप्रशासनस्य कार्यम् अन्तिमजनं यावत् प्रापणमस्ति। एतदर्थम् अभियानस्य अन्तर्गतं संघटनस्य प्रायः 1000 जनपदेषु 16,000 च प्रशिक्षणशिबिराणाम् आयोजनं भविष्यति। दिल्लीराज्यसम्बद्धायाः अपराधशाखायाः दलं सूचनां दातुं ह्यः दिल्ली शिक्षामन्त्रिपदासीनायाः अतिशी इत्येतस्याः गृहं यावत् गतवत्। आप इत्येतस्य दलस्य विधायकानां क्रयणं कर्तुं प्रयतते। असौ इत्यस्मिन् आरोपे आरक्षिदलं ताम् उद्दिश्य सूचनां दातुं गतवत् आसीत्। असौ दिल्ल्याः मुख्यमन्त्री अरविन्द केजरीवालः च गतेषु दिवसेषु एव आम आदमी पार्टी इत्येतस्य दलस्य कां विधायकान् स्वपक्षे कर्तुं धनेन क्रयणप्रयासं कृतवन्तौ इति आरोपः अस्ति। एतान् आरोपान् गम्भीरान् विचार्य दिल्ल्यारक्षिदलम् एतस्य विषयस्य अन्वेषणम् आरब्धवदस्ति। एतदन्तर्गतम् अपराधशाखायाः अधिकारी अपि ह्यः स्वयम् अतिशी इत्यस्याः गृहं गत्वा सूचनां दातुं प्रवृत्तः दृष्टः। भाजपादलीयः नेता हरीश खुराना इत्यसौ आप नेतृभ्यः सूचनप्रदानविषये अवदत् यत् यदि अरविन्द केजरीवालः अतिशी इत्यसौ च मिथ्या अभाषतां तर्हि ताभ्याम् उत्तरं दातव्यं स्यात्। उभाभ्यां सम्बद्धः प्रबलः विधिः सम्मुखीकरणीयः स्यादिति। झूठ बोला है तो उसका जवाब तो देना पड़ेगा, चाहे वो आतिशी हो चाहे वो अरविंद केजरीवाल हो। अब नहीं चलने वाला कि आप आरोप लगाओ और भाग जाओ। आपने अगर आरोप लगाए हैं तो सबूत तो देने पड़ेंगे, ये बात तय है। जिस प्रकार से आपने भारतीय जनता पार्टी के ऊपर आतिशी जी ने भी और अरविंद केजरीवाल जी ने भी आरोप लगाया कि भारतीय जनता पार्टी के लोग आम आदमी पार्टी के एमएलए को खरीदना चाहते हैं और लोटस 2 करना चाहते हैं। लोटस 1 में भी आपने यही आरोप लगाए थे और लोटस 2 में भी आपने यही कहा कि हम भारतीय जनता पार्टी करना चाहती है। तो भारतीय जनता पार्टी का हर व्यक्ति एक बात पूछ रहा है आपसे कि ऐसे व्यक्ति कौन से एमएलए हैं जो आप कह रहे हो खरीदना चाहते हैं, उनके नाम बताइए
और जो व्यक्ति खरीद रहे हैं भारतीय जनता पार्टी के, जरा उनके नाम बता दीजिए। अब नहीं चलने वाला, अब तो आपको नाम बताने होंगे, अन्यथा कानून का सामना करना होगा। दिल्ली भाजपाध्यक्षः वीरेन्द्र सचदेवा इत्यसौ दिल्ली मुख्यमन्त्रिणः अरविन्द केजरीवालस्य कृते संसूचननिर्गमनप्रकरणे तस्य प्रवर्तननिदेशालये अनुपस्थितिमालक्ष्य उक्तवान् यत् केजरीवालस्य प्रकरणे प्रदर्श्यमानं पलायनं साधयति यत् मद्यप्रवञ्चनाप्रकरणे तस्य अपि उत्तरदायित्वमस्ति इति। कांग्रेसदलस्य न्याययात्रा यत्र यत्र गच्छति तत्र तत्र विपक्षगता दलसंयुतिः कष्टानि सम्मुखीकरोति इति प्रतिभाति। पश्चिमबङ्गालस्य बिहारस्य च अनन्तरं ह्यः झारखण्डस्य धनबादतः कांग्रेसदलस्य न्याययात्रा गता। तदनन्तरं यात्रायाः ओडिशा झारखण्डमार्गेण उत्तरप्रदेशं यावत् आगमनं निर्धारितमस्ति। तावत् न्याययात्रायां भागग्रहणस्य प्रश्ने सपा इत्यस्य दलस्य अध्यक्षः अखिलेश यादवः अवदत् यत् अनेकानि बृहद् आयोजनानि जायन्ते किन्तु अस्मभ्यं न किमपि आमन्त्रणं तथा प्राप्यते। बेंगलुरुनगरे भारतीय जनता पार्टी इत्येतत् दलं ह्यः कांग्रेस सांसदस्य डी.के. सुरेशस्य निवासस्य बहिः विरोधं कृतवत्। कांग्रेस सांसदः डी.के. सुरेशः अर्थसङ्कल्पपत्रस्य विषये अनर्गलां टिप्पणीं कृतवान् आसीत् यत् दक्षिणभारतात् धनम् उत्तरभारते आवण्टितं भवति इति एतेन एव विवादः उत्पन्नः। बिहारराज्यस्य नवनियुक्तः उपमुख्यमन्त्री सम्राट् चौधरी इत्यसौ ह्यः रक्षामन्त्रिणं राजनाथ सिंहम् अमिलत्। तेन उक्तं यत् सः बिहारे नूतनप्रशासनस्य सङ्घटनानन्तरं तस्य सुचारुतया सञ्चालनाय रक्षामन्त्रिणः परामर्शजातं गृहीतवान् इति। दिया है बिहार के विकास के जो कमिटमेंट। जम्मूकश्मीरस्य श्रीनगरे हिमपातानुभवः जायमानः अस्ति। हिमपातकारणात् मार्गेषु घनं हिमपत्रं दृष्टिं। श्रीनगरस्य डल इत्याख्यस्य सरोवरस्य तटे हिमपातस्य आनन्दं लभमानाः अनेके पर्यटकाः अपि दृष्टिं गताः। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।